पशुपतिमतं वैष्णवमिति प्रभिन्ने
प्रस्थाने परमिदमदं पात्रमिति च रुचीनां वैचित्र्या ऋजुकुटिलनानापथजुषां नुनामेको गम्य त्वमसि पयसां गदति व्यस्त विषये समस्तेऽप्ये तस्मिन् पुरमथन तैर्विस्मित इव सुवन् चिरेमि त्वां न खलु ननु दृष्टा चितो मूयति कलह यदुत्तिं सुत्राम्रो वरद परमोच्चैरपि सति अजश्चक्रे बाण परिजन विधेयस्त्रिभुवन न कच्चित्रं तस्मिन् परिवसितरि त्वच्चरणयो न तस्याप्युन्नत्यै भवति शिरसस्त्वयि श्रियमहो विकार
शिशुपत्य परिभव खलु परतन्त्रा प्रभुधियः धनुष्पाणेर्यातम्
प्रसन्तं तेऽपि त्यजति न मृगव्याधरभसः विष्णाय च नमो नमः सर्वा।
यजसे विश्वोत्पत्तौ भवाय नमो नमः। प्रबलतमसे तत्संहारे हराय नमो नमः। जनसुखकृते सत्वोद्रिक्तौ मृडाय नमो नमः। प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः। कृशपरिणति चेतः क्लेशवश्यं क्वचेदं क्वच तव गुणसीमोल्लङ्घिनी शश्वद्रुद्धिः। इति चकितममन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम्। असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमुर्वी। लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानां ईश पारं न याति। असुरसुरमुनीन्द्रैः अर्चितस्येन्दुमौले ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य। सकलगुणवरिष्ठः पुष्पदन्ताभिधानो रुचिरमलघुवृत्तैः स्तोत्रमेतच्चकार। अहर हर नवद्यं दुर्जटे स्तोत्रमेतत् पठति परम भक्त्या शुद्धचित्त पुमान्यः। स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवां कीर्तिमांश्च। महेशान्नापरो देवो महिम्नो नापरास्तुतिः। अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोपरम्। दीक्षादानं तपस्तीर्थम् ज्ञानं यागादिकाः क्रियाः महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशीम्। कुसुमदशननामा सर्वगन्धर्वराजः शिशुशशिधरमौलेः देवदेवस्य दासः। स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षीद् दिव्यदिव्यं महिम्नः। सुरवरमुनिपूज्यम् स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेतः। व्रजति शिवसमीपं किन्नरैस्तूयमानः तव नमिदममोघं पुष्पदन्तप्रणीतम्। आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारी
शिवमीश्वरवर्णनम्। इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रियतां मे सदा शिवः। तव तत्त्वं न जानामि कीदृशोऽस्ति महेश्वर, यादृशोऽसि महादेव, तादृशाय नमो नमः। एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते। पङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन प्रीणितो भवति भूतपतिर्महेशः।